श्री राधे प्रिय दर्शकों, स्वागत है आपका हमारे यूट्यूब चैनल पर। आज हम जानेंगे कि अपने पितृ देवताओं को संतुष्ट करने के लिए उन्हें कौन सा मंत्र जपना चाहिए एवं इस मंत्र को नियमित रूप से जपने से पितरों की आत्मा को संतोष मिलता है एवं शांति मिलती है। आइए प्रारंभ करते हैं। ओम पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। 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 ओम
पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ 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 पितृभ्यः स्वधायिभ्यः
पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः
पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः
पितृगणाय च नमः। ॐ पितृभ्यः स्वधायिभ्यः पितृगणाय च नमः।